अथ दशमोऽध्यायः। श्रीशुक उवाच। खट्वाङ्गाद्दीर्घबाहुश्च रघुस्तस्मात् पृथुश्रवः अजस्ततो महाराजस्तस्माद्दशरथोऽभवत्। तस्यापि भगवानेश साक्षात् ब्रह्ममयो हरिः अंशांशेन चतुर्धागात् पुत्रत्वं प्रार्थितः सुरैः राम लक्ष्मण भरत शत्रुघ्न इति संज्ञया। तस्यानुचरितं राजन् ऋषिभिस्तत्त्वदर्शिभिः श्रुतं हि वर्णितं भूरि त्वया सीतापतेर्मुहुः। गुरुवर्थे त्यक्तराज्यो व्यचरदनुवनं पद्मपद्भ्यां प्रियायाः पाणिस्पर्शाक्षमाभ्यां रुजितपथरुजो यो हरीन्द्रानुजाभ्यां वैरूप्याच्छुर्पणख्यः प्रियविरहरुषारोपितभ्रूविजृम्भ त्रस्ताब्धिर्बद्धसेतुः खलदवदहनः कोसलेन्द्रोऽवतान्नः। विश्वामित्राद्वरेयेण मारीचाद्या निशाचरः पश्यतो लक्ष्मणस्यैव हता नैऋतपुङ्गवाः। यो लोकवीरसमितौ धनुरैषमुग्रम् सीता स्वयंवरगृहे त्रिशतोपनीतम् आदाय बालगजलील इवेक्षयष्टिम् सज्जीकृतं नृपविकृष्य बभञ्जमध्ये जित्वानुरूपगुणशीलवयोऽङ्गरूपाम् सीताभिधां श्रियमुरस्य विलब्धमानाम् मार्गे व्रजन् भृगुपतेर्व्यनयत्प्ररूढम् दर्पं महीमकृतयस्त्रिरराजबीजाम् यः सत्यपाशपरिवीतपितुर्निदेशम् स्त्रैणस्य चापि शिरसा जगृहे सभार्यः राज्यं श्रियं प्रणयिनः सुहृदो निवासम् त्यक्त्वा ययौ वनमसूनिवमुक्तसङ्गः रक्षस्वसुर्व्यकृतरूपमशुद्धबुद्धेस्तस्याखरत्रिशिरदूषणमुख्यबन्धुन् जग्ने चतुर्दशसहस्रमपारणीय कोदण्डपाणिरटमान उवास कृच्छ्रम् सीताकथा श्रवणदीपितहृच्छयेन सृष्टं विलोक्य नृपते दशकन्धरेण जग्नेऽद्भुतेन वपुषा श्रमतोपकृष्टो मारीचमाशु विशिखेन यथा कमुग्रहा रक्षोदमेन वृकवत् विपिने समक्षम् वैदेहराजदुहितर्यपयापितायाम् भ्रात्रावने कृपणवत्प्रियया वियुक्तः स्त्रीसङ्गिनां गतिमिति प्रतयंश्चचार दग्ध्वात्मकृत्य हतकृत्यमहन् कबन्धम्
सख्यं विधाय कपिभिर्दयिता गतिं तैः बुद्ध्वाथवालिनिहते प्लगवेन्द्रसैन्यैर्वेलामगात् समनुजो जभवार्चिताङ्घ्रिः यद्रोषविभ्रमविवृक्तकटाक्षपात सम्भ्रान्तनक्रमकरो भयगीर्णघोषः सिन्धुशिरस्यर्हणं परिगृह्य रूपे पादारविन्दमुपगम्य बभाष एतत् न त्वां वयं जडधियोऽनुविदाम भूमन् कूटस्थमादिपुरुषं जगतामधीशम् यत्सत्त्वतः सुरगणा रजसप्रजेशा मन्योऽस्य भूतपतयः स भवान् गुणेशः कामं प्रयाहि जहि विश्ववसो वमेऽहम् त्रैलोक्यरावणमवाप्नुहि वीरपत्नीम् बध्नीः सेतुमिह ते यशसो वितत्यै गायन्ति दिग्विजयिनो यमुपेत्य भूपः बद्धो दधौ रघुपतिर्विविधाद्रिकूटैः सेतुं कपीन्द्रकरकम्पितभूरुहाङ्गैः सुग्रीवनीलहनुमत्प्रमुखैरनीकैर्लङ्कां विभीषणदृशा विशदग्रदग्धाम् सा वानरेन्द्रबलरुद्धविहारकोष्ठ श्रीद्वारगोपुरसदो वलभे विटङ्का निर्भज्यमानधिषणध्वज हेमकुम्भ शृङ्गाटका गजकुलैर्हृदिनेव घूर्णा रक्षपतिस्तदवलोक्य निकुम्भकुम्भ धूम्राक्षदुर्मुखसुरान्तनरान्तकादिन् पुत्रं प्रहस्तमतिकाय विकम्पनादिन् सर्वानुगान् समहिनो दत्तकुम्भकर्णम् तां यातु दानपृतनामसि शूलचाप प्रासृष्टिशक्तिशरतोमरखड्गदुर्गाम् सुग्रीवलक्ष्मणमरुत्सुतगन्धमादनीलाङ्गदर्क्षपनसादिभिरन्वितोगात् तेनीकपारघुपतेरविपत्य सर्वे द्वन्द्वं वरूथमिव पत्तिरथाश्वयोधैः जग्नुर्द्रुमैर्गिरिगदेषु विरङ्गदाढ्यः सीताभिमर्शहतमङ्गलरावणेशान् रक्षपति स्वबलनष्टिमवेक्ष्य रुष्ट आरुह्य यानकमथाभिससार रामम् स्वस्यन्दने द्युमतिमातलिनोपनीते विभ्राजमानमहनन्निशितैक्षुरप्रैः रामस्तमाह पुरुषादपुरीशयन्नः
कान्तासमक्षमसतापहृताश्ववत्ते त्यक्तत्रपस्य फलमद्य जुगुप्सितस्य यच्छामि काल इव कर्तुरलङ्घ्यवीर्यः एवं क्षिपन्दनुषि सन्दितमुत्ससर्ज बाणं सवज्रमिव तद्हृदयं बिभेद सुसृग्वमन्दशमुखेर्न्यपतद्विमानाद्दाहेति जल्पति जने सुकृतीवरिक्तः ततो निष्क्रम्य लङ्काया यातु धान्यः सहस्रशः मन्दोदर्या समं तस्मिन् प्ररुदत्य उपाद्रवन् स्वान् स्वान् बन्धून् परिष्वज्य लक्ष्मणेषु विरर्दितान् रुरुदुःसुस्वरं दीना नन्त्य आत्मानमात्मना हा हतास्म वयं नाथ लोकरावण रावण कं यायाच्छरणं लङ्का त्वद्विहीना परार्दिता नैवं वेद महाभाग भवान् कामवशं गतः तेजोनुभावं सीताया येन नीतो दशामि मां कृतैषा विधवा लङ्का वयं च कुलनन्दन देहकृतोन्नं गृध्राणामात्मा नरकहेतवे श्रीशुक उवाच स्वानां विभीषणश्चक्रे कोसलेन्द्रानुमोदितः पितृमेधविधानेन यदुक्तं साम्परायिकम् ततो ददर्श भगवान् शोकवनिकाश्रमे क्षामां स्वविरहव्याधिं शिंशपामूलमास्थितां रामप्रियतमां भार्यां दीनां भिक्षान्वकम्पत आत्मसन्दर्शनाह्लादविकसन्मुखपङ्कजाम् आरोप्यारुरुहे यानं भ्रातृभ्यां हनुमद्युतः विभीषणाय भगवान् दत्त्वा रक्षो गणेशताम् लङ्कामायुष्य कल्पान्तं ययौ चीर्णव्रतपुरीम् अवकीर्यमाणकुसुमैर्लोकपालार्पितैः पथे उपगीयमानचरितः शतधृत्यादिभिर्मुदा गोमूत्रयावकं श्रुत्वा भ्रातरं वल्कलाम्बरम् महाकारुणिकोतप्यज्जटिलं स्थण्डिलेशयम् भरतप्राप्तमाकर्ण्य पौरामात्यपुरोहितैः पादुके शिरसिन्यस्य रामं प्रत्युद्यतोऽग्रजं नन्दिग्रामात् स्वशिबिरात् गीतवादित्रनिस्वनैः ब्रह्मघोषेण च मुहुः पठद्भिर्ब्रह्मवादिभिः स्वर्णकक्षपताकाभिर्हेमे चित्रध्वजैरथैः सदश्वैः रुक्मसन्नाहैर्भटैः पुरटवर्मभिः श्रेणिभिर्वारमुख्याभिर्वृत्यैश्चैव पदानुगैः पारमेष्ट्यान्युपादाय पण्यान्युच्चावचानि च पादयोर्न्यपतत्प्रेम्णा प्रक्लिन्न हृदये क्षणः पादुकेऽन्यस्य पुरतः
प्राञ्जलिर्बाष्पलोचनः तमाश्लिष्य चिरं दोर्भ्यां स्नापयन्नेत्रजैर्जलैः रामो लक्ष्मणसीताभ्यां विप्रेभ्यो येर्हसत्तमः तेभ्यः स्वयं नमश्चक्रे प्रजाभिश्च नमस्कृतः धुन्वन्त उत्तरासङ्गान् पतिं वीक्ष्य चिरागतम् उत्तरः कोसलामाल्यैः किरन्तो नन्दृतुर्मुदा पादुके भरतो गृह्णाच्चामरव्यजनोत्तमे विभीषणस्य सुग्रीवः श्वेतशत्रं मरुत्सुतः धनुर्निषङ्गान् शत्रुघ्नः सीतातीर्थकमण्डलुम् अबिभ्रदङ्गदखड्गं हेमं चर्मर्क्षरान् नृप पुष्पकस्थोन्वितस्त्रीभिः स्तूयमानश्च वन्दिभिः विरेजे भगवान् राजन् ग्रहेश्चन्द्र इवोदितः भ्रातृभिर्नन्दितः सोऽपि सोत्सवां प्राविशत्पुरीं प्रविश्य राजभवनं गुरुपत्निः स्वमातरम् गुरुन् वयस्यावरजान् पूजितप्रत्यपूजयत् वैदेही लक्ष्मणश्चैव यथावत् समुपेयतुः पुत्रान् स्वमातरस्तास्तु प्राणांस्तन्व इवोत्थितः आरोप्याङ्के विषिञ्चन्त्यो बाष्पो गैर्विजहुषुचः जटा निर्मुच्य विधिवत् कुलवृद्धैः समं गुरुः अभ्यषिञ्चत् यथैवेन्द्रं चतुस्सिन्धुजलादिभिः एवं कृतशिरस्नानः सुवासास्त्रग्वलङ्कृतः स्वलङ्कृतैः सुवासोभिर्भ्रातृभिर्भार्यया बभौ अग्रहेदासनं भ्राता प्रणिपत्य प्रसादितः प्रजास्वधर्मनिरता वर्णाश्रमगुणान्वितः जुगोप पितृवद्रामो मेनिरे पितरं च तं त्रेतायां वर्तमानायां कालकृतसमोऽभवत् रामे राजनिधर्मज्ञे सर्वभूतसुखावहे वनानि नद्यो गिरयो वर्षाणि द्वीपसिन्धवः सर्वे कामदुगा आसन् प्रजानां भरतर्षभ नादे व्याधे जराग्लानि दुःखशोकभयक्लमः मृत्युश्चानिच्छतां नासीत् रामे राजन्यदोक्षजे एकपत्नीव्रतधरो राजर्षिचरितशुचिः स्वधर्मं गृहमेधीयं शिक्षयन् स्वयमाचरत् त्रिम्णानवृत्त्या शीलेन प्रशयावनता सती धिया प्रिया च भावज्ञा भर्तुः सीता हरन्मनः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां नवमस्कन्धे रामचरिते दशमोऽध्यायः।